श्री गणेशाय नमः। अथ श्री सूर्य दिव्य कवच स्तोत्रम् विनियोगः। ओम अस्य श्री सूर्य नारायण दिव्य कवच स्तोत्र महामन्त्रस्य हिरण्यगर्भ ऋषिः अनुष्टुप् छन्दः। श्री सूर्य नारायणो देवता सुंबीजां यां शक्तिः यां कीलकम् श्री सूर्य नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। अथ करन्यासः। ओम श्री सूर्य नारायणाय अंगुष्ठाभ्यां नमः। पद्मनी वल्लभाय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। भास्कराय अनामिकाभ्यां नमः। मार्तण्डाय कनिष्ठिकाभ्यां नमः। आदित्याय करतल करपृष्ठाभ्यां नमः। लोकत्रयीति दिग्बन्धः ध्यानम् त्रिमूर्तिरूपां विश्वेशां शूलमुद्गरधारिणम् हिरण्यवर्णं सुमुखां छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः। एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो
नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्याम् पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्याम् पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः
मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्तरैमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु
ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः
एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा
सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः। एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः। एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्।
संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षो पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं
यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः अहोरात्रो सदा पातु कर्मसाक्षी परन्तपः आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलोत्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः धूम्रनिमेर्कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो उरु पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मनि प्रियः जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः
सहस्रभानुर्मे विद्याम् पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्म साक्षी परन्तपः आदित्यकवचम् पुण्यम् यः पठेत् सततं शुचिः सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात् संवत्सरेण कालेन सुवर्णतनुतां व्रजेत् क्षयापस्मारकुष्ठादि गुल्मव्याधिर्विवर्जितः सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत् आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद् विचक्षणः एकभुक्तां व्रतं सम्यक् संवत्सरमथाचरेत् पुत्रपौत्रान् लभे लोके चिरञ्जीवी भविष्यति।